भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसाम्परिष्टाय वसिने वनवासिने तत्त्वज्ञानसुधा निमग्नाय महीयसे आंजनेूराय ते जन्म मृत्युभयघ्नाय सर्वक्लेशय चिष्टा प्रेतभूतशाचा भयहारिणी यतनानाशनायास्तु नमो मर्कटरूपिणे यक्ष सर्पवृत् चिकभिहृते महाबलाय वीराय चिरञ्जीवनबुद्धते हारिणे वज्रदेहाय चोलङ्गितमहादये बलिनामग्रग्रण्याय नमो न पाहि मारुते लाभदुषित्वामेवासु हनुमान् रा क्षसान्तक यशो जयञ्च मे देहि शत्रून्नाशनाशया स्वाश्रिता या एवं स्तौतिमारुतिं हानिकुतो भवत्तस्य सर्वत्रा विजयी भवेत् हानिकुतो भवेत्तस्य सर्वत्र विजयी भवे ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसाम्परिष्टाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय सूराय सुग्रीवासचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च निर्दिष्टाय प्रेतभूतपिशाचाभयहारिणे यतनानाशनायास्तु नमो मर्कटरूपिणे यक्ष सर्पवृत् चिकभिहृते महाबलाय वीराय चिरञ्जीवनबुद्धते हारिणे वज्रदेहाय चोलङ्गितमहाये बलिनामग्रग्रण्याय नमो न पाहि मारुते लाभदुषित्वा मेवासु हनुमान् रा क्षसान्तक यशोजयं जयञ्च मे देहि शत्रून्नाशनाशया स्वाश्रिता नामभयदं या एवं स्तौतिमारुतिं हानिकुतो भवत्तस्य सर्वत्रा विजयी भवेत् हानिकुतो भवेत्तस्य सर्वत्र विजयी भवे ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसाम्परिष्टाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय सूराय सुग्रीवासचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च निर्दिष्टाय प्रेतभूतपिशाचा यतनानाशनायास्तु नमो मर्कटरूपिणी यक्षराक्षसशार्दूला सर्पवृच्छिकभीहृते महाबलाय वीराय चिरञ्जीवनबुधते हारिणे वज्रदेहाय चोल्लङ्गितमहाभये बलिनामग्रग्रण्याय नमो न पाहि मारुते लाभदोषित्वा मेवासु हनुमान् राक्षसान्तक यशोजयं जयञ्च मे देहि शत्रून्नाशनाशया स्वाश्रिता नामभयदं या एवं स्तौतिमारुतिं हानिकुतो भवत्तस्य सर्वत्रा विजयी भवेत् हानिकुतो भवेत्तस्य सर्वत्र विजयी भवे ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसाम्परिष्टाय वसिने वनवासिने तत्त्वज्ञानसुधा निमग्नाय महीयसे आञ्जनीयाय सूराय सचिवायते जन्म मृत्युभयघ्नाय सर्वक्शराय चिष्टा प्रेतभूत भयहारिणी यतनानाशनायास्तु नमो मर्कटरूपिणे यक्ष सर्पवृत् चिकभिहृते महाबलाय वीराय चिरञ्जीवनबुद्धते हारिणे वज्रदेहाय चोलङ्घितमहाभये बलिनामग्रग्रण्याय नमो न पाहि मारुते लाभदुषित्वा मेवासु हनुमान् क्षसान्तक यशोजयं जयञ्च मे देहि शत्रून्नाशनाशया स्वाश्रिता नाम नामभयदं या एवं स्तौतिमारुतिं हानिकुतो भवत्तस्य सर्वत्रा विजयी भवेत् हानिकुतो भवेत्तस्य सर्वत्र विजयी भवे ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नशोकवनायास्तु दग्धलङ्काय वाग्मिनि गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसाम्परिष्टाय वसिने वनवासिने तत्त्वज्ञानसुधा सिन्धु निमग्नाय महीयसे आञ्जनीयाय शूराय सुग्रीवासचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च निर्दिष्टाय प्रेतभूतपिशाचाभयहारिणे यतनानाशनायास्तु नमो मर्कटरूपिणे यक्ष सर्पवृत् चिकभीहृते महाबलाय वीराय चिरञ्जीवनबुद्धते हारिणे वज्रदेहाय चोलङ्गितमहाभये बलिनामग्रग्रण्याय नमो न पाहि मारुते लाभदुषित्वा मेवासु हनुमान् क्षसान्तक यशो जयञ्च मे देहि शत्रून्नाशनाशया स्वाश्रिता नामभयदं या एवं स्तौतिमारुतिं हानिकुतो भवत्तस्य सर्वत्रा विजयी भवेत् हानिकुतो भवेत्तस्य सर्वत्र विजयी भवे ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसाम्परिष्टाय वसिने वनवासिने तत्त्वज्ञानसुधा सिन्धु निमग्नाय महीयसे आंजनेूराय ते जन्म मृत्युभयघ्नाय सर्वक्लेशय चिष्टा प्रेतभूतशाचा भयहारिणी यतनानाशनायास्तु नमो मर्कटरूपिणे यक्ष सर्पवृत् चिकभिहृते महाबलाय वीराय चिरञ्जीवनबुद्धते हारिणे वज्रदेहाय चोलङ्गितमहादये बलिनामग्रग्रण्याय नमो न पाहि मारुते लाभदोषित्वा मेवासु हनुमान् रा क्षसान्तक यशो जयञ्च मे देहि शत्रून्नाशनाशया स्वाश्रिता नामभयदं या एवं स्तौतिमारुतिं हानिकुतो भवत्तस्य सर्वत्रा विजयी भवेत् हानिकुतो भवेत्तस्य सर्वत्र विजयी भवे ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसाम्परिष्टाय वसिने वनवासिने निमग्नाय महीयसे आञ्जनेयाय सूराय सुग्रीवासचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च निर्दिष्टाय प्रेतभूतपिशाचाभयहारिणे यतनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्धूला सर्पवृच्छिकभीहृते महाबलाय वीराय चिरञ्जीवनबुद्धते हारिणे वज्रदेहाय चोल्लङ्गितमहाभये बलिनामग्रग्रण्याय नमो न पाहि मारुते लाभदुषित्वा मेवासु हनुमान् राक्षसान्तक यशोजयं च मेदेही शत्रून्नाशनाशया स्वाश्रिता नामभयदं या एवं स्तौतिमारुतिं हानिकुतो भवत्तस्य सर्वत्रा विजयी भवेत् हानिकुतो भवेत्तस्य सर्वत्र विजयी भवे ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसाम्परिष्टाय वसिने वनवासिने निमग्नाय महीयसे आञ्जनेयाय सूराय सुग्रीवासचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च निर्दिष्टाय प्रेतभूतपिशाचाभयहारिणे यतनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूला सर्पवृच्छिकभीहृते महाबलाय वीराय चिरञ्जीवनबुद्धते हारिणे वज्रदेहाय चोल्लङ्गितमहाभये बलि नामग्रग्रण्याय नमो न पाहि मारुते लाभदोषित्वामेवासु हनुमान् राक्षसान्तक यशो जयं च मे देहि शत्रून्नाशनाशया स्वाश्रिता नाम भयदं या एवं स्तौतिमारुतिम् हानिकुतो भवत्तस्य सर्वत्र विजयी भवेत् हानिकुतो भवेत्तस्य सर्वत्र विजयी भवेत् इति मन्त्रात्मकं श्रीमारुतिस्तोत्रं सम्पूर्णम्